अथ वश्यवाराहि स्तोत्रम् ध्यानं तारे तारिणि विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनि वाचाचलावारुणि लक्ष्मीकारिणि कीर्तिधारिणि महासौभाग्यसन्धायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम् अथ स्तोत्रम् अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्थम् पुरा देवेन निर्मितं तस्माद्वश्य वाराहि सर्वान्मे यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वशमानय अन्तर्बहिश्च मनसि व्यापारेषु सभासु च यथा मामेवं स्मरति तथावश्यं वशं कुरु चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु मन्मथस्मरणाद्रामारतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनयकामदे मृगपक्ष्यादयाः सर्वे दृष्ट्वा प्रेममोहिताः अनुगच्छति मामेव त्वत्प्रसादाद्दयां कुरु वशीकरणकार्यार्थं यत्र यत्र प्रयुञ्जति सम्मोहनार्थं वर्धित्वात् तत्कार्यं तत्र कर्षय वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते तथा मां कुरुवाराहि वस्य कार्यप्रदर्शय वशीकरणबाणास्त्रं भक्त्यापद्धिनिवारणं तस्माद् वश्य वाराही जगत्सर्वं वशं कुरु वश्यस्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नरः अभीष्टं प्राप्नुयाद्भक्तो रमाम् राज्यं व्यधापि वः इति अथर्वशिखायां वश्यवाराहि स्तोत्रं सम्पूर्णम्